जहि विधि होई नाथ हित मोरा, करहु सुबेग दास मैं तोरा। भोला सब दुख काटो हमारा, ओ भोले शंकर सब दुख काटो हमारा। ओम श्री द्वादश ज्योतिर्लिंगानि सौराष्ट्रे सोमनाथं च श्रीशैलमल्लिका अर्जुनम् उज्जैनी नाम महाकाल ओंकार मल्लेश्वरम पल्लायायं वैद्यनाथं च डाकनिया भीमशंकरम सेतुबंदे तु रामेशं नागेशं द्वारिकावने वाराणस्यं तु विशेषरं त्र्यंबके गोमती तटे हिमालय तु केदारं ग्रीष्मेशं च शिवालय एतानि ज्योतिर्लिंगानि सायं प्रातः पठन्तरः सप्तजन्म कृतं पाप स्मरण विनश्यति। जय विधि होई नाथ हित मोरा, करहु सुबेग दास मैं तोरा।